अस्माकं प्रवासः आगच्छन्तु पुनरेकवारं भवतः दर्शनमपि भविष्यति अत्र नहीं आगच्छन्तु मम गृहेपि आगच्छन्तु अत्र परिचय थोड़ा बाद में उसी टाइम अगर मालूम रहता तो जरूर आपसे नहीं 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 आई आई चरण स्पर्श उधरी करने की अरे नहीं नहीं अवश्य आगच्छन्तु भवतां स्वागतं मम गृहे वतिष्ठन्तु चिंता नास्ति भवता होटल इत्यादिकं गृह्यते तदपेक्षया अहं व्यवस्थां करोमि तत्र मठेषु तत्र प्रकोष्ठाः सम्यक् भवन्ति तत्र भोजनादिकमपि शुद्धं मिलति यावत् पर्यन्तं इच्छा भवति तावत् पर्यन्तं स्थातुं शक्यते धर्मसंघः अस्ति बहवः मठाः एवं भूताः सन्ति यत्र गेस्ट् हाउस् इत्यादिकं सम्यक् अस्ति इदानीं तु मम अस्माकं आचार्यस्य द्वितीयवर्षस्य पठनम् आरम्भं भवति डिस्टेंस एजुकेशन आम आम कुतः कुतः राष्ट्रीय संस्कृत संस्था मुंबई केंद्र परीक्षा केंद्र वयं निश्चितं कृतवन्तः ओहो मुंबई केंद्र तत्र बोध कुमार झा महोदय सन्ति तत्र प्राचार्य अस्ति शर्मा किं नाम अस्ति तस्य कुमार शर्मा एतादृशं कमपि एकं चित् सन्देशं वयं प्राप्तवन्तः यदा परीक्षा कृते ते स्थगितं कृतवन्तः तस्मिन् समये एकं पत्रं यतोहि केन दत्तं केन दत्तं सुबोध कुमार शर्मा एतादृशं किमपि नास्ति सुबोध शर्मा तु भोपाले अस्ति एकं पत्रम् आसीत् परीक्षा कृते परीक्षा न भविष्यति अनन्तरं सूचयिष्यामि एतं तत्र देवदत्त सरोदे महोदया सन्ति बोध कुमार झा महोदया सन्ति नवीन मिश्रः देवदत्त महोदय इदानीं पुरीं स्थान परिवर्तनं कृतवान् तत्र देवदत्त सरोदे महोदयस्य एवं सा सन्देशं प्रेषितवान् आसीत् तत्र ईआर नारायणन महोदय आसीत् सतु गतः पुनः एके स्थूलकायः कश्चन आसीत् वैयाकरणः अस्माकं परिचयः नास्ति यतोहि केवल परीक्षार्थं वयं तत्र गतवन्तौ अत्र इदानीमपि द्वितीयवर्षस्य कृते पुस्तकानि ततः कथं प्राप्स्यामः कथं पठनं भविष्यति सा एव समस्या अपि अस्ति किं इदानीं तु कोरोना कारणात् न भविष्यति यतोहि भारं बहु अधिकम् अस्ति पुस्तकानाम् एकस्य छात्रस्य कृते प्रायेण पञ्च षट् किलो भविष्यति निषेधः अपि अस्ति कुवैत् प्रशासन द्वारा निषेधः अपि अस्ति ते चिन्तयन्ति यत् धार्मिक पुस्तकम् अतः आनयितुमपि न एष्यन्ति एवम् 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 तर्हि भारते ईदृशी जीविका अस्ति न वा वृत्तिः कुवैत् देशे यथा अस्ति पंकज पुरोहित के साथ हम लोग लगातार परिभाषेन्दु शेखर अस्ति ना बहु सहायं करोति अस्माकं एकम् एक अस्माकं पाठः अस्ति परिभाषेन्दु शेखरस्य यूट्यूब मध्ये अस्तु क्रमशः एकैकां परिभाषा हिंदी भाषायां तत्र समस्या नास्ति भाषायां समस्या नास्ति अस्तु पश्यतु केवलं परिभाषेन्दु शेखर इति लिखतु तत्र आगच्छति क्रमेण प्रथमः पाठः द्वितीयः पाठः एवं सम्पूर्णानन्द विश्वविद्यालये वैदिक गुरुकुलं पतञ्जलि हरिद्वारम् अस्तु अस्तु इदानीं टैप् करोतु परिभाषेन्दु शेखर तत्र यूट्यूब् मध्ये यथा पश्यतु अत्र अस्ति अस्ति भवतः व्याख्यानमेव पश्यतु तत्र किं लिखितम् अस्ति अस्ति परिभाषेन्दु शेखर अस्ति वन् परिभाषा टू थ्री अस्ति एवमेवम् ओपन् करोतु ग्रहणे प्रत्यग्रहणे ओपन् करोतु किञ्चित् शेर् करोमि वा स्क्रीन् नै ओपन् करोतु तत् क्षणं महोदय पश्यतु एवं प्रीतिजी पश्यतु अत्र चलति यूट्यूब् मध्ये गुरुजी प्रणाम प्रणाम प्रणाम
माता जी प्रणाम प्रणाम माता जी दृष्टवती महोदय वैदिक गुरु यशो वर्धताम जी जी माता जी यशो हरि वृद्धताम जी जी माता जी प्रणाम माता जी हाँ कल्याण हो बेटा कल्याण श्री आचार्य जी का प्रवचन जी माता जी बहुत अधिक कहा जाना है संति कल का प्रवचन दो बार बढ़िया प्राइण कति गुरुजी प्रणाम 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 गुरुजी हाँ गुरुजी मंगलाचरण करना है कर दी कर दी कर दी करिए सच्चिदानंद रूपाय विश्वोत्पत्यादिहेतवे तापत्रय विनाशाय श्री कृष्णाय वयम् नमः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः बस बस बहुत अच्छा मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपा तमहं वंदे परमानंद माधवं पुनरेकवारं अंतर्जाल माध्यमेन संबद्धानां तत्र भवतां भवतां समेषां विदुषां छात्राणां हार्दं स्वागतं अभिनंदनं भवतां समेषां कृते एका सूचना अस्माभिः दीयते अस्माकं विश्वविद्यालयेन संपूर्णानंद नंदेन शास्त्र प्रौढिः आरब्धा अस्ति तत्र बहुनां विदुषां प्रतिदिनं व्याख्यानं जायते अद्य प्रभृति मया दृष्टं प्रौढ मनोरमायाः अजन्त पुलिंग प्रकरणम् आरब्धमस्ति यदि भवन्तः अजन्त पुलिंग प्रकरणं पठितुम् इच्छन्ति तत्र संपूर्णानंद संस्कृत विश्वविद्यालय से आमुख पटले गत्वा तत् प्रकरणं पठितुं शक्नुवन्ति अतः भवतां कृते अयं शुभ अवसरः वर्तते इति निवेद्य अहम् इदानीं पाठं ब्रवीमि गतदिने अस्माभिः हरेः कारिकाद्वयम् अधीतम् आसीत् कारिकायाः विषयः आसीत् यत्र एकस्मिन्नेव द्रव्ये एकस्मिन्नेव पदार्थे क्रियाद्वय निरूपितं कर्मत्वादिकं वर्तते तत्र का विभक्तिरानेया तत्रापि समस्या कुत्र वर्तते यत्र एक क्रिया निरूपिता कर्मत्वादिशक्तिः उक्ता अपर क्रिया निरूपिता कर्मत्वादिशक्तिः अनुक्ता तदा विभक्तिद्वयं प्राप्नोति तस्याम अवस्थायां का विभक्तिर विधेया इति संशयः भवति तत्र हरिणा एका व्यवस्था दत्ता अस्ति सा व्यवस्था इत्थं प्रतिपादिता प्रधानक्रिया द्रष्टव्या पुनश्च गौणक्रिया द्रष्टव्या गौणक्रिया निरूपिता कर्मत्वादि शक्तिः उक्ता अनुक्ता वा प्रधानक्रिया निरूपिता कर्मत्वादि शक्तिः यदि उक्ता तदा अनुक्तापि उक्तवत् प्रकाशते प्रधान क्रिया निरूपित अनुक्ता वर्तते गौण क्रिया निरूपिता उक्ता वर्तते तदा उक्तापि अनुक्तवत् प्रकाशते इयं व्यवस्था मूले दत्ता अस्ति आहत्य इदं जातं
इदं तात्पर्यम् या खलु प्रधान क्रिया तादृश प्रधान क्रिया निरूपिता या खलु कर्मत्वादि शक्तिः ताम शक्तिम उक्ताम अनुक्ताम वा आदाय तत्र तत्र विभक्तिर आनेया इति निष्कर्षः फलितः। किंतु अत्र प्रश्नः भवति न केवलं भर्तृहरिः प्रमाणम्, यदि स्वेन किञ्चित् हरिः वदति तत् प्रमाणं भवितुं नार्हति। भवतां समेषां कृते इदं निवेदनम्। व्याकरणशास्त्रे मुनित्रयस्य प्रामाण्यं वर्तते। मुनित्रय वचनानुकूलं यदि अन्यस्य कस्यचित् वचनं तदपि प्रमाणं भवितुम् अर्हति। मुनित्रय विरुद्धं वचनं प्रमाणं नास्ति इति सत्यम्। अतेव शिष्ट पदेन व्याकरणे पाणिनिः कात्यायनः पतञ्जलिर्वा गृह्यते, नान्यः कश्चन। तत्र शिष्टः नाम सकल शब्द धार्मिक साधुत्व प्रकार ज्ञानवान शिष्टः, तादृशः पाणिनिः कात्यायनः पतञ्जलिर्वा भवितुम् अर्हति। अतः भट्टोजी दीक्षितस्य, नागेशस्य, हरिदीक्षितस्य, भर्तृहरेर्वा तत्र मुनि विरुद्धं वचनं कदापि व्याकरणे प्रमाणं भवितुं नार्हति। अतः हरिणा कारिकाद्वयं प्रोक्तम् इति सत्यम्। सा कारिका भाष्य सम्मता यदि नास्ति तदा सा कारिका प्रमाणं भवितुं नार्हति। अतेव इदानीं हरिदीक्षितः वदति स्वादुमी रमुलिति सूत्रम्। तत्र यः विषयः प्रतिपादितः वर्तते तमेव विषयम् अनुवदति एतत् कारिकाद्वयम्। अर्थात् अनयोः कारिकयोः स्वातन्त्रेण विषयप्रतिपादनं नास्ति, अपि तु स्वादुमी रमुल इति सूत्रे ये विषयाः प्रतिपादिताः, ये अर्थाः प्रतिपादिताः सन्ति तदर्था अनुवादिन्यौ इमे कारिके द्वे वर्तते इदानीं प्रतिपादयति। पंक्तिरित्थं वर्तते इदञ्च स्वादुम रमुलिति सूत्रे भाष्ये स्पष्टम्। तत्रत्य भाष्यार्थानुवादिन्यौ चेमे हरि कारिके इत्यन्यत्र प्रपञ्चितम्। अर्थात् स्वादुमी रमुल इति सूत्रस्थं यद भाष्यम् तस्य भाष्यस्य यो हि अर्थः तमेव अर्थम् अनुवदतः इमे कारिके वर्तेते। अतः अपूर्वे द्वे कारिके नास्तः, अपि तु भाष्यार्था अनुवादिन्यौ इमे द्वे कारिके। तत्रत्य नाम स्वादुमी रमुल इति सूत्रस्थ भाष्यार्थानुवादिन्यौ च इमे हरिकारिके इत्यन्यत्र प्रपञ्चितम्। एवं उभय निरूपित शक्तेर अनविधाने, इदानीं एकः नूतनः विषयः। उदाहरणद्वयं वस्तुतः अत्यव मया गतदिने ततः पूर्वमपि उक्तम्। अयं ग्रन्थः सर्वेषां कृते अत्यन्तम् उपकारकः, अतः सर्वैरेव अयं विषयः अवश्यं श्रोतव्यः। मूले वाक्यद्वयं दत्तमासीत्, पक्वं ओदनं भुङ्क्ते इति एकं वाक्यम्, ओदनः पक्त्वा भुज्यते इति द्वितीयं वाक्यम्। अत्र वाक्यद्वये कीदृशी स्थितिः? एकत्र पक्वं ओदनं भुङ्क्ते इत्यत्र भुङ्क्ते इत्यत्र ते प्रत्ययः कर्तरी वर्तते, अतः प्रधानम् या खलु भुजिक्रिया तन्निरूपिता ओदनगता या खलु कर्मत्वशक्तिः सा शक्तिः अनुक्ता। किन्तु गौणीभूता या क्रिया पाकक्रिया तन्निरूपितापि ओदने कर्मत्वशक्तिः वर्तते, किन्तु सा कर्मत्वशक्तिः पक्वः इत्यत्र तप्रत्येन उक्ता वर्तते। अतः गौण क्रिया निरूपितां
उक्ताम करमत्व शक्तिम आदाय प्रथमा प्राप्नोति, किंतु प्रधानीभूत भुजिक्रिया निरूपिताम करमत्व शक्तिम आदाय द्वितीया प्राप्ता। तत्र प्रधान क्रिया निरूपिता करमत्वादि शक्ति यथा अस्ति तथा व्यवस्था उक्ता, एवमेव ओदनः पक्त्वा भुज्यते इत्यत्रापि क्रियाद्वयम्, एका पाकक्रिया अपरा भुजिक्रिया। तत्र प्रधानभूता या भुजिक्रिया तन्निरूपिता ओदनगता कर्मत्वशक्ति उक्ता, अतेव तत्र पक्त्वा इत्येतद् घटक पचधात्वर्थ पाकक्रिया निरूपिता या अनुक्ता कर्मत्वशक्ति ही ओदनगता ताम शक्तिमादाय द्वितीया न भवति, अपितु प्रधान शक्त्यनुरोधेन तत्र प्रथमा एव जायते, एषा व्यवस्था मूले दत्ता वर्तते। अर्थात एकस्मिन् द्रव्ये शक्तिद्वयं वर्तते, किंतु सा शक्ति ही एकया क्रियया उक्ता अपरया क्रियया अनुक्ता, तदा प्रधान क्रिया निरूपितां शक्तिमादाय व्यवस्था। किंतु एकः प्रश्नः भवति, जत्र एकस्मिन् द्रव्ये शक्तिद्वयं वर्तते, प्रधान क्रिया निरूपितापि शक्ति अप्रधान क्रिया निरूपितापि शक्ति, किंतु शक्तिद्वयमपि अनुक्तम् अनभिहितम्, तदा का विभक्ति आनेया। तत्र अप्रधान क्रिया निरूपिता या खलु कर्मत्व शक्ति तन्निमित्तिका विभक्तिर् भवेन् न वा भवेत् इति शंका इदानीं भवति। इदं ध्येयम् यत्र एका शक्ति उक्ता अपरा अनुक्ता तत्रत्या व्यवस्था तु अवगता अस्माभिः, किंतु यत्र प्रधान क्रिया निरूपितापि शक्तिः अनुक्ता अप्रधान क्रिया निरूपितापि शक्तिः अनुक्ता तत्र का विभक्तिः भवेत् इति चिंता वर्तते। क्वचित् क्वचित् तादृशं वैषम्यं वर्तते। एकम् उदाहरणं प्रस्तौति इदानीं हरिदीक्षित, यथा रामः ग्रामं गन्तुम् इच्छति। पश्यतु अत्र रामः ग्रामं गन्तुम् इच्छति, अत्रापि धातुद्वयम्, धातुद्वयेन उपस्थापिता अत्र भिन्ना भिन्ना क्रिया वर्तते। गन्तुम् इत्यत्र गमधातुः, गमधातुना संयोगानुकूल व्यापारो निगद्यते। पुनः इच्छति इत्यत्र इस धातुः, तेन धातुना इच्छानुकूल व्यापारः उच्यते। इदानीं व्यापारद्वयम्, अन्यः विषयः वर्तते। पश्यतु गन्तुम् इत्यत्र तुम्नु प्रत्ययः भावे, इच्छति इत्यत्र ति प्रत्ययः कर्तरि, एतावता ग्रामम् इत्यत्र यस्तावत् ग्रामपदार्थः तदगता या खलु कर्मत्वशक्तिः सा शक्तिः प्रधान क्रिया निरूपितापि वर्तते, अथ च अप्रधान क्रिया निरूपितापि तत्र कर्मत्वशक्ति वर्तते। एकमत्र ध्येयम्, अत्र ग्रामपदार्थः गमधात्वर्थ क्रियायाः कर्म, पुनः इच्छति इत्यत्र इस धात्वर्थ क्रियायाः कर्म, किंतु ग्राम पदार्थः गमन क्रिया च एते उभे इच्छायाः कर्मणि भवतः। अर्थात ग्राम पदार्थे गम धात्वर्थ क्रिया निरूपितमपि कर्मत्वमस्ति, इच्छति इत्यत्र इस धात्वर्थ निरूपितमपि कर्मत्वं ग्राम पदार्थे वर्तते, किंतु इस धात्वर्थ निरूपितं कर्मत्वं ग्रामेपि अस्ति गमनेपि अस्ति इति विशेषः। पुनरेकवारं अहं वदामि, अत्र ग्राम पदार्थः गन्तुम् इत्यस्यापि कर्मकारकम्, इच्छति इत्यस्यापि कर्मकारकम्, किंतु ग्रामः ग्रामं गन्तुम् एतद्वयमपि, अर्थात ग्राम पदार्थः
गमनंच एतद्वयम् इच्छतीत्यस्य कर्मकारकमस्ति। तरहि ग्राम पदार्थे गम धात्वर्थ क्रिया निरूपितमपि कर्मत्वम्। पुनः इस धात्वर्थ इच्छा अनुकूल व्यापार निरूपितमपि कर्मत्वम्। अर्थात कर्मत्व शक्ति द्वयम् वर्तते, किंतु अत्र शाब्दम् प्राधान्यम् दृश्यते, तदा इसी क्रिया प्रधानं क्रिया वर्तते। गमी क्रिया तावत् गौणी भूता क्रिया वर्तते, किंतु यान विशेषः क्रिया द्वय निरूपिता ग्रामगता कर्मत्व शक्ति ही अनुक्ता एव वर्तते। अतः इदानीं का विभक्तिर भवेत्। यदि प्रधान क्रियां पश्यामः तदा कर्मत्व विशिष्टार्थवाचकात् ग्राम प्रातपदिकात् सदा द्वितीया एव भवेत्। अर्थात ग्रामम गन्तुम इच्छति अयमेव प्रयोगः भवेत्। किंतु एकम सूत्रम कारक प्रकरणे भवद्भिः सर्वैरपि अधीयते, गत्यर्थ कर्मणि द्वितीया चतुर्थ्यौ चेष्टायाम अनध्वनि। यदा गत्यर्थ कर्म वर्तते तदवाचकात् प्रातपदिकात् द्वितीया चतुर्थ्यौ भवतः। अतः अत्र गम धातुः गत्यर्थकः, तत्र गम धात्वर्थः गतिः, तन्निरूपितं कर्मत्वं ग्राम पदार्थे। अतः गति निरूपित कर्मत्व विशिष्टः जः अर्थः ग्राम पदार्थः, तदवाचकं ग्राम प्रातपदिकं तस्मात् प्रातपदिकात् द्वितीयया चतुर्थ्या उभाभ्यां भाव्यमिदानीं। अर्थात् द्वितीयापि भवति चतुर्थीपि भवति, यथा रामः ग्रामं ग्रामाय वा गच्छति इत्यत्र, यथा उदाहरणं तत्र दत्तं वर्तते। तर्हि पश्यतु ईदृशे स्थलेपि प्रधान क्रियानुरोधेनैव व्यवस्था भवेत्, तदा अत्र प्रधानं क्रिया इसी क्रिया, तदनुरोधेन नित्यमेव अत्र द्वितीया स्यात्। इष्यते चतुर्थ्यपि एतावता। इदानीं हरिदीक्षितेन उच्यते यत्र कर्मत्वादिशक्तिः तत्र गौण प्रधान क्रियाभ्याम् उभाभ्याम् निरूपिता वर्तते, किंतु शक्तिद्वयमपि अनुक्तम् तस्याम् अवस्थायाम्। यथा प्रधान क्रिया निरूपिताम् शक्तिमादाय विभक्ति, तदवदेव गौणभूत क्रिया निरूपिताम् कर्मत्वादिशक्तिम् आदायपि विभक्तिर्भवति। अतेव इच्छतीति प्रधान क्रियानुरोधेन यथा द्वितीया, तथैव गन्तुम् इति गत्यर्थक धातुमादाय गौणभूताया क्रिया गतिक्रिया ताम क्रियामादाय तन्निरूपिता या अनुक्ता कर्मत्व शक्तिः ताम शक्तिमादाय अत्र द्वितीयापि भवति चतुर्थ्यपि भवति। अतः अयम् तृतीयः कल्पः। स्थलत्रयम् इदानीं यावत् अस्माभिः अवगतम्। कीदृशं कीदृशं स्थलम्? एकम् स्थलमस्ति यत्र प्रधानक्रियया कर्मत्वादिशक्तिः अनुक्ता, यथा पक्वम् ओदनं हुङ्क्ते, किन्तु अप्रधानक्रिया निरूपिता कर्मत्वादिशक्ति उक्ता, एकम् स्थलम्। द्वितीयम् स्थलं कथमस्ति? प्रधानक्रिया निरूपिता कर्मत्वादिशक्ति उक्ता, किंतु अप्रधान क्रिया निरूपिता कर्मत्वादि शक्ति अनुक्ता, यथा ओदनः पक्त्वा भुज्यते। अत्र प्रधान क्रिया भुजि क्रिया तन्निरूपिता कर्मत्व शक्ति अनुक्ता, किंतु अप्रधान क्रिया या वर्तते पाक क्रिया तन्निरूपिता कर्मत्व शक्ति अनुक्ता, तथापि अनुक्ता उक्तवद् भवति। पक्वम ओदनं भुङ्क्ते इत्यत्र तु उक्तापि अनुक्तवद् भवति स्थलद्वयम्। तृतीयः कल्पः इदानीं दत्तः वर्तते यत्र गौण प्रधानाभ्याम् कर्मत्वादिशक्तिः अनुक्ता एव वर्तते, तादृशे स्थले
ताम ताम शक्ति मादाय सासा विभक्तिर जायते, अर्थात प्रधान क्रियानुरोधनी अपि विभक्तिर भवति, अप्रधान क्रियानुरोधनी अपि विभक्तिर भवत्येव। अतेव ग्रामम गन्तुम इच्छति इत्यत्र यथा इच्छति इति प्रधानी भूताया इसी क्रिया तन्निरूपिताम अनुक्ताम कर्मत्व शक्तिमादाय द्वितीया तद्वदेव अप्रधानी भूताया गमनक्रिया तादृश क्रिया निरूपिताम ग्रामगताम अनुक्ताम कर्मत्व शक्तिमादाय चतुर्थ्यपि भवति। अतेव ग्रामम ग्रामाय वा गन्तुम इच्छति, यदि सर्वत्र प्रधानम क्रियामेव पश्यामः तर्हि प्रकृते उदाहरणे तत्र प्रधानी भूता क्रिया इसी क्रिया ताम क्रियामादाय द्वितीयैव स्यात् न तु कदापि अत्र चतुर्थी भवेत्। किंतु यत्र एकेन उक्ता अपरेण अनुक्ता तत्र तु सा व्यवस्था एव लगति या व्यवस्था हरिणा प्रोक्ता वर्तते। अत्रापि पश्यतु ग्रामः गन्तुम् इष्यते, अत्र किं जातम् इदानीं प्रधानी भूताया इसी क्रिया तन्निरूपिता कर्मत्व शक्तिस्तावत् उक्ता वर्तते। गन्तुम् इत्यत्र तुमुन् प्रत्ययस्य भावे विधानात् गमि क्रिया निरूपिता कर्मत्व शक्ति अनुक्ता, किंतु अनुक्तापि सा कर्मत्व शक्ति उक्तवत् प्रकाशते। अतेव चतुर्थी कदापि न भवति, द्वितीया चतुर्थ्यौ कदापि न भवतः। तत्र इष्यते इत्यत्र प्रधानी भूताया इसी क्रिया तन्निरूपिताम् उक्ताम् कर्मत्व शक्तिमादाय नित्यं प्रथमा इव जायते। अतेव इष्यते गन्तुम् ग्रामः अथवा ग्रामः गन्तुम् इष्यते अयमेव प्रयोगः प्रथमान्त प्रयोगः इव जायते, न तु द्वितीयान्त प्रयोगः न वा चतुर्थ्यन्त प्रयोगः, इयं व्यवस्था शास्त्रे वर्तते। अतः यदा वयं भाषायां वाक्यानि ब्रूमः तदा अस्माभिः एते नियमाः अवश्यं पालनीयाः। इमे नियमा कठिनापि न सन्ति, अत्यन्तं सरलाः सरलतमाः नियमाः इमे सन्ति। अतः इमान् नियमान् विज्ञाय भाषा प्रयोक्तव्या अस्माभिः, तदेव वक्ति अत्र। एवम् उभय निरूपित शक्तेर अनविधाने, उभय अर्थात् गौण प्रधान क्रिया निरूपित शक्तेः अनविधाने किं भवति, गुणक्रिया निरूपित शक्तेरपि अभिधायिनी विभक्तिर भवति। ईदृशे स्थले या गुणभूता क्रिया तन्निरूपिता या कर्मत्वादि शक्तिः तदवाचिकापि विभक्तिः जायते एव। यथा ग्रामं गन्तुम् इच्छति ग्रामाय गन्तुम् इच्छति, यतः अत्र या प्रधानक्रिया तन्निरूपितापि कर्मत्वशक्ति अनुक्ता, अथ च या गमिक्रिया अप्रधानक्रिया तन्निरूपितापि कर्मत्वशक्ति अनुक्ता। अतः गौणीभूता या गमिक्रिया तन्निरूपिताम् अनुक्ताम् कर्मत्वशक्तिमादाय चतुर्थी अपि प्रवर्तते एव। अतेव ग्रामाय गन्तुम् इच्छति अयमपि प्रयोगः साधुताम् भजते, तदेव वक्ति। गुणक्रिया निरूपित शक्तेरपि अभिधायिनी विभक्तिर भवति, यथा ग्रामाय गन्तुम् इच्छति ग्रामं गन्तुम् इच्छति इति च। इष्यते ग्रामो गन्तुम् इत्यादौ प्रधानेसि क्रिया निरूपित शक्तेरभिधाने गुण निरूपितायाः अपि अभिधानात् न कदापि चतुर्थी द्वितीये भवतः, यथा मया पूर्वम् उक्तम्। ग्रामो गन्तुम् इष्यते इत्यत्र या खलु प्रधानी भूता क्रिया इसी क्रिया तन्निरूपिता या कर्मत्व शक्तिः ताम कर्मत्व शक्तिम आदाय प्रथमा एव भवति, यतः उक्तः स्वर्थः प्रातपदिकार्थ संपन्नः प्रातपदिकार्थ मात्रे प्रथमा एव भवति। अतः इष्यते इत्यत्र इसी क्रिया निरूपिता उक्ता या कर्मत्व शक्तिः, किंतु गन्तुम् इत्यत्र गमी क्रिया निरूपिता अनुक्तापि कर्मत्व शक्ति इदानीम् उक्तवत् प्रकाशते, उक्ता भवति। अतेव अत्र
द्वितीया चतुर्थ्यौ न कदापि भवतः अपि तत्र प्रधानक्रिया निरूपिताम् उक्ताम् कर्मत्व शक्तिमादाय तत्र प्रातपदिकार्थ मात्रे प्रथमैव जायते। अर्थात तत्र प्रधानक्रिया निरूपित शक्ति उक्ता तरहि अप्रधान क्रिया निरूपिता अनुक्तापि कर्मत्व शक्ति इदानीं उक्तायो भवति अतिदेशः अयम्। अर्थात तत्र अनुक्ता कर्मत्व शक्ति ही नैव दृश्यते प्रातपदिकार्थ मात्रं प्रतीयते एवञ्च प्रातपदिकार्थ मात्रे तत्र प्रथमा एव जायते। इष्यते ग्रामो गन्तुम् इत्यादौ प्रधाने सि क्रिया निरूपित शक्तेर अभिधाने गुण निरूपितायापि अभिधानात् न कदापि चतुर्थी द्वितीये गमेर ग्रामः कर्म इसेस्तु उभे कर्मणि इति तत्सूत्रे भाष्ये स्पष्टम्। अत्र यथा मया पूर्वमुक्तम् ग्रामः गन्तुम् इष्यते कदाचित् कश्चन बुरियात् ग्राम पदार्थस्तावत् इसी क्रियाया कर्मेव नास्ति तदा भक्ति ग्रंथकारः नैव साक्षात् भगवान भाष्यकारः पतंजलि रेव ब्रूते अत्र ग्रामः गन्तुम् इष्यते अत्र गमधात्वर्थ क्रियाया ग्रामेव कर्मकारकम् नान्यत् कर्म किन्तु इसी क्रियाया यथा गमनम् कर्म गमन क्रिया कर्मकारकम् तद्वदेव ग्रामः अपि कर्मकारकम्। अतः गमनस्य ग्रामेव कर्म किन्तु इसी क्रियाया ग्रामः गमनम् एतद्वयमपि कर्मकारकम्। अतः ग्राम पदार्थे यदि इसी क्रिया निरूपितमपि कर्मत्वम् आगतम् अर्थात् प्रधान क्रिया निरूपितं कर्मत्वम् आगतं चेत् तच्च कर्मत्वम् उक्तम्। अतः अप्रधान गमन क्रिया निरूपिता अनुक्ता कर्मत्व शक्तिरपि उक्तवत् प्रकाशते उक्ता इव भवति। अतः ग्राम इत्यत्र प्रातपदिकार्थ मात्रे प्रथमा एव जायते नान्या विभक्ति। अतः प्रातपदिकार्थ मात्रे अत्र प्रथमा एव भवति तदेव भक्ति अत्र गमेर ग्रामः कर्म इसेस्तु उभे कर्मणि इति तत्सूत्रे भाष्ये अस्पष्टम्। तत्सूत्रे नाम अत्र तत्सूत्रे इत्यस्य अर्थः कृतः तत्र स्वादुमी डमुलीति सूत्रे अत्र स्वादुमीति सूत्रे भाष्ये अत्र व्याख्यानं तथा न दत्तं किन्तु तत्रैव भवेत् इति मन्ये प्रकृतार्थं भाष्यान्तरं कृतम्। तत्सूत्रे यतो हि प्रसङ्गः इदानीं चलति स्वादुमी डमुलीति सूत्रस्य प्रसङ्गः अस्तु अग्रे कस्यचित् दूरवाणी आगच्छति अस्तु इदानीं वदति इष्यते ग्रामो गन्तुम् इत्यादौ प्रधाने इसि क्रिया निरूपित शक्तेरभिधाने गुण निरूपितायापि अभिधानात् न कदापि चतुर्थी द्वितीये गमेर इदानीं गमेर ग्रामः कर्म इसेस्तु उभे कर्मणि इति तत्सूत्रे भाष्ये स्पष्टम् एवञ्च उभयत्रापि आवृत्त्या शाब्दान्वयः इत्येव प्रतीयते। एकः अत्र महान् विषयः चर्चितः वर्तते पश्यतु अयम् विषयः प्रोक्तः तदनन्तरम् एकं पक्षान्तरं मूले उपस्थापितम् आसीत् वस्तुतस्तु इत्यादिना एकं दूरवाणी कस्यचित् आगच्छति मुहुर्मुहु एकं विषयान्तरं तत्र उपस्थापितं वर्तते मूले किम् आसीत् ओदनः पक्त्वा भुज्यते इत्यत्र क्रियाद्वयं वर्तते एका क्रिया प्रधानम् अपरा तत्र पाकक्रिया तत्र गौणी वर्तते। अस्याम् स्थितौ किं भवति प्रधानक्रियानिरूपितां
अनुक्त कर्मत्व शक्ति मादाय उक्त कर्मत्व शक्ति मादाय प्रथमा एव भवति द्वितीया न भवति इति उक्तम आसीत्। अनंतरम उक्तम नैव पक्त्वा ओदनः भुज्यते ईदृशे स्थले विभक्ति द्वयमपि भवितुम् अर्हति। कथम भवितुम् अर्हति? शाब्दान्वयम् आर्थान्वयम् चादाय। यदा ओदन पदार्थस्य भुज्यते इति प्रधानक्रियया साकं शाब्दः अन्वयः तदा तदनुरोधनी विभक्तिर्जायते। यदा च ओदन इत्यस्य भुज्यते इत्यनेन साकं शाब्दः अन्वयः नास्ति अपितु शाब्दः अन्वयः पक्त्वा इत्यनेन साकं तदा तत्र द्वितीयापि भवितुम् अर्हति। शाब्दान्वयश्च एक कालावच्छेदेन क्रियाद्वयेन साकं भवितुं नार्हति इति मूले प्रतिपादितम् आसीत्। अतः शाब्दान्वयम् आदाय अर्थान्वयं च आदाय ईदृशेषु वाक्येषु विभक्तिद्वयम् अस्माभिः कर्तुं शक्यते। तत्र शाब्दान्वयः नाम साक्षादन्वयः, शब्दतः यः अन्वयः प्रतीयते, शाब्दबोध विषयः यः सम्बन्धः प्रतीयते स एव अन्वयः शाब्दान्वयः। यथा अन्वय एवं भवति, किं भवति? ओदनं पक्त्वा भुज्यते। ओदनं पक्त्वा, ओदनम् इत्यस्य पक्त्वा इत्यत्र शाब्दान्वयः, पुनः भुज्यते किं भुज्यते इत्याकांक्षायां पश्चात् ओदनः इति आयाति। त्रयी पक्त्वा इत्यत्र त्वा प्रत्ययः भावे वर्तते, तेन साकं यदि शाब्दान्वयः तदा तु द्वितीया भवति। यदा एवं पक्त्वा ओदनः भुज्यते, ओदनः भुज्यते इति भुज्यते इत्यनेन साकं शाब्दः अन्वयः, किं पक्त्वा इति अर्थाकांक्षायां ओदनं पक्त्वा, पश्चात् मानसबोधः, मानसबोधान्वयः तदा तु तत्र किं भवति? अर्थान्वयः पक्त्वा इत्यनेन साकं तदा द्वितीया न भवति अपितु ओदना भुज्यते इति शाब्दान्वयम् आदाय प्रथमा एव भवति इति मूले उक्तम् आसीत्। किन्तु अमुम् इदं भाष्यं पर्यालोचयामः पश्यामश्चेत् तदा इदमेव भाति, क्रियाद्वयेन साकं यौगपद्येन शाब्दान्वयः एव कर्तव्यः। अर्थात् पक्त्वा इत्यनेन साकं भुज्यते इत्यनेन साकं एक कालावच्छेदेन ओदन पदार्थस्य शाब्दः एव अन्वयः, न कयाचिदपि क्रियया साकं अर्थान्वयः। यदि उभयत्र यौगपद्येन शाब्दान्वयः तदा तु तत्र प्रधानक्रिया निरूपितां उक्तां कर्मत्वशक्तिमादाय प्रथमा एव भवति न कदापि द्वितीया। किन्तु एकात्र चिंता वर्तते, यथा भैरवी टीकायां लिखितं भवन्तः सर्वे विद्वांसः पश्यन्त्यपि सर्वदा टीका ग्रंथं, एवमस्ति कश्चनपि शब्दः एकवारं एकम् अर्थं उक्त्वा विरमति, अर्थान्तरं तया एव शक्त्या न ब्रवीति। अतेव उक्तमपि वर्तते सकृदुच्चरितः शब्दः सकृदेवार्थं गमयति। त्रयी ओदनः पक्त्वा भुज्यते इत्यत्र एकवारमेव उच्चरितः वर्तते ओदनः इति शब्दः पदं वा, तदुपस्थापितः एकेव ओदनपदार्थः, तस्य एकस्य ओदनपदार्थस्य एककालावच्छेदेन कथं पक्त्वा इत्यत्रापि अन्वयः, भुज्यते इत्यत्रापि उभयत्रापि कथं शाब्दान्वयः भवितुं नार्हति। तदा अत्र भैरव मिश्रः वदति अत्र आवृत्तिर्सूचिता, अर्थात् ईदृशेषु वाक्येषु यत्र क्रियाद्वयं भवति क्रियाद्वयेन साकं एकस्यैव ओदनादि पदार्थस्य यदा अन्वयः कर्तव्यः भवति स च अन्वयः आवृत्त्या एव सम्भवति नान्येन प्रकारेण। अतः ओदनः ओदनः इति आवृत्तिं कृत्वा ओदनः
पक्त्वा ओदनः भुज्यते एवं बोधः भवति किं कर्तुं शक्यते अत्र यथा रीतिः वर्तते सा रीतिः एवमेव ग्रंथकर्त्रा उच्यते कस्यचिद् अन्यस्यापि मतं तत्र दत्तं वर्तते किं मतं तत्र शब्दः अन्वयः भवेत् एकस्य अपरस्य च अर्थान्वयः भवेत् अथापि प्रधानक्रिया निरूपितां कर्मत्वशक्तिम् आदाय एव व्यवस्था न तु अप्रधानक्रिया निरूपितां कर्मत्वशक्तिम् आदाय व्यवस्था न भवति यदि उभयत्र शब्दान्वयः अंगीक्रियते तदा तु चिन्ता एव नास्ति प्रधानक्रिया निरूपितां शक्तिम् आदाय सासा विभक्तिरानया यदि एकेन साकं शब्दः अपरेण साकं अर्थः अन्वयः अथापि प्रधानक्रिया निरूपितां उक्ताम् अनुक्ताम् वा कर्मत्वशक्तिम् आदाय विभक्तिर्भवति न कदापि अप्रधानक्रिया निरूपितां कर्मत्वशक्तिम् आदाय विभक्तिर्भवति किन्तु एकः विषयः भवद्भिः सदा स्मर्तव्यः अयं नियमः तत्रैव प्रवर्तते यदा एकस्मिन् द्रव्ये क्रियाद्वय निरूपितं कर्मत्वादिशक्तिद्वयं यत्र च प्रधानक्रिया निरूपितं कर्मत्वं भिन्ने द्रव्ये अप्रधानक्रिया निरूपितं कर्मत्वादिशक्तिः भिन्ने द्रव्ये पृथक् पृथक् द्रव्ये शक्तिः तिष्ठति तदा तु अयं नियमः न प्रवर्तते यथा ओदनं पक्त्वा ग्रामः गम्यते पश्यतु ईदृशे स्थले किमस्ति ओदनः पक्त्वा ग्रामो गम्यते अत्र गम्यते इत्यनेन साकं ओदनम् इत्यस्य ओदनपदार्थस्य शाब्दः अर्थो वा अन्वयः एव नास्ति यतः ओदनपदार्थे पाकक्रिया निरूपितमेव कर्मत्वम् ग्रामः इत्यत्र ग्रामपदार्थे गमीक्रिया निरूपितमेव कर्मत्वम् एकस्मिन् द्रव्ये क्रियाद्वयनिरूपितं कर्मत्वद्वयं नास्ति एतावता ओदनं पक्त्वा इत्यत्र द्वितीयायो भवति प्रधानक्रियानुरोधनी विभक्तिर्नास्ति यतः तन्निरूपिता तस्मिन् ओदनपदार्थे कर्मत्वादिशक्तिरेव नास्ति एवमेव ग्रामो गम्यते इत्यत्र प्रधानक्रिया निरूपिता एव कर्मत्वशक्तिः अप्रधानक्रिया निरूपिता कर्मत्वशक्तिर्नास्ति एतावता ग्रामो गम्यते इत्यत्रापि चिन्ता नास्ति तत्र एकक्रिया निरूपिता एकस्मिन्नेव द्रव्ये कर्मत्वशक्तिः सा च उक्ता उक्ता अतः प्रातिपदिकार्थ सम्पन्ना तत्र प्रातिपदिकार्थ मात्रे प्रथमैव अतः इमे विषयाः यावन्तः विषयाः मया प्रोक्ता ते विषयावधेयाः इदानीं चत्वारः कल्पाः अस्माभिः लब्धाः एकः कल्पः कुत्र पक्वम् ओदनं भुङ्क्ते द्वितीयः कल्पः कुत्र यत्र अस्माभिः यथा ओदनः पक्त्वा भुज्यते तृतीयः कल्पः कुत्र रामः ग्रामं ग्रामाय वा गन्तुम् इच्छति चतुर्थः कल्पः कुत्र यत्र भिन्ने भिन्ने द्रव्ये भिन्न भिन्न क्रिया निरूपितं कर्मत्वं यथा ओदनं पक्त्वा ग्रामो गम्यते अतः एषु चतुर्षु स्थलेषु चतुर्विधाः नियमाः सन्ति तान् नियमान् अनुनिशम्य विभक्तिरस्माभिः देया आनया वर्तते अतिरिक्तः यः कल्पः वर्तते स कल्पः मूले नास्ति किन्तु मूलाद् अभिव्यज्यते सपक्षः भैरवी टीकायाम् अत्रैव प्रदत्तः वर्तते सा टीका भवती सर्वैः अवलोकनीया तथैव अत्र वदति एवञ्च उभयत्र आवृत्त्या शाब्दः अन्वयः इत्येव प्रतीयते अत्र प्रयोगे गमीक्रियापेक्षे द्वितीया चतुर्थ्यौ न कदापि भवतः इति कैयटात् यद्यपि भाष्यं प्रमाणं दत्तं चेत् कैयटः प्रमाणम् इति कथनस्य आवश्यकता नास्ति तथापि कैयटः अपि प्रमाणम् इति ब्रवीति कैयटेनापि उक्तं किमुक्तं ग्रामो गन्तुम् इष्यते इत्यत्र किं भवति गौणीभूताया गमीक्रिया तन्निरूपितां अनुक्तां कर्मत्वशक्तिमादाय द्वितीया चतुर्थ्यौ न भवति अत्र प्रयोगे गमीक्रियापेक्षे माने अप्रधानक्रियां निमित्तीकृत्य द्वितीया चतुर्थ्यौ न कदापि भवतः इति कैयट ग्रन्थात् इति कैयटः एवञ्च
एतद् विरोधात् ओदनं पक्त्वा इत्यादि इष्टमेव यत् केनचित् प्राचीनेन वस्तुतस्तु पक्त्वा इत्यादिना साधु इत्यन्तेन उक्तं तद् अतितुक्षम्। इदानीं वदति भो मूले उक्तं भट्टोजी दीक्षितेन वस्तुतस्तु अर्थात् ओदनं पक्त्वा भुज्यते पक्त्वा ओदनः भुज्यते इति साधु व्यवस्थिते यद् उक्तं तद् अतितुक्षम्। कुतः भाष्य विरुद्धत्वात् कुतः तत्र क्रियाद्वयेन साकं एक कालावच्छेदेन शाब्दः एव अन्वयः भवति न तु अर्थान्वयः। एवञ्च उभयत्र यदि शाब्दः अन्वयः कुतः प्रतीयते ग्रामो गन्तुमिष्यते इति भाष्य प्रयोगात् कैयट वचनाच्च यतो हि भाष्य कृता युक्तम् अत्र द्वितीया चतुर्थी द्वितीये न भवतः कैयटे नापि प्रोक्तम् द्वितीया चतुर्थ्यौ न कदापि भवतः अर्थात् क्रियाद्वयेन साकम् इत्र शाब्दः एव अन्वयः अतः प्रधानक्रिया निरूपिताम् उक्ताम् कर्मत्व शक्तिमादाय ओदन इत्यत्र प्रथमा एव भवति नान्या विभक्तिः। एवञ्च वस्तुतस्तु इत्यादिना यत् कस्यचित् मतं भट्टोजी दीक्षितेन प्रतिपादितं तद् अतितुक्षं भाष्य विरुद्धत्वात्। यद्यपि मूलग्रन्थात् एवं भाति भट्टोजी दीक्षितस्य अभिमतमिदं किन्तु तथा नास्ति। भाष्यकारः भट्टोजी दीक्षितः तत्र निर्भरः नास्ति इति वदति ऐरव मिश्रः। अतेव पूर्वं ओदना पक्त्वा भुज्यते इदं प्रतिपादितं अनन्तरम् उक्तं वस्तुतस्तु इत्यादिना। अयं ग्रन्थः वस्तुतः खण्डनाय न तु मण्डनाय। तर्हि वस्तुतस्तु इति कथम् उक्तं यथा दीनचतुष्टयात् मया प्रोक्तं स्वरूपव्याक्रिया एव पराक्रिया। यदि कस्यचित् विदुषः जनस्य वा आचारः विचारः स्वरूपं सम्यक् नास्ति तस्य कुत्सितस्य स्वरूपस्य उद्घाटनमेव तस्य पराजय। तथैव इदं मतं युक्तं नास्ति अतः अयुक्तस्य मतस्य प्रतिपादनं यत् कृतमस्ति तत् प्रतिपादनमेव तस्य खण्डनम्। अतः स्वरूपव्याक्रिया एव पराक्रिया इति प्रतिपादितम् तदेव वदति। एवञ्च एतद् विरोधात् ओदनं पक्त्वा इत्यपिष्टमेव यत् केनचित् प्राचीनेन वस्तुतस्तु पक्त्वा इत्यादिना साधु इत्यन्तेन उक्तं तद् अतितुक्षम् अर्थात् वस्तुतस्तु एतत् सर्वं कस्यचित् प्राचीनस्य ग्रन्थः यथा ग्रन्थस्य स्वरूपं तथा एव स ग्रन्थः अवतारितः भट्टोजी दीक्षितेन। तत्र अयं दीक्षितः नैव सम्मतः वर्तते। स्वरूपव्याक्रिया एव प्राक्रिया इति न्यायेन स ग्रन्थः अत्र प्रदत्तः वर्तते तदेव भक्ति। एवञ्च एतद् विरोधात् ओदनं पक्त्वा इत्यपि इष्टमेवेति यत् केनचित् प्राचीनेन वस्तुतस्तु पक्त्वा इत्यादिना साधु इत्यन्तेन उक्तं तद् अतितुक्षम्। बीच बीच में फोन लो। एवञ्च एतद् विरोधात् ओदनं पक्त्वा इत्यपिष्टमेव यत् किञ्चित् प्राचीनेन वस्तुतस्तु पक्त्वा इत्यादिना साधु इत्यन्तेन उक्तं तदतितुक्षं बोध्यं। स्वरूपव्याक्रिया इति न्यायेन तथैव अनुवदति वस्तुतस्तु इत्यादिना। अवगतमेव स्वरूपव्याक्रिया एव पराक्रिया इति न्यायेन यथा प्राचीनस्य ग्रन्थः तं ग्रन्थं तथैव अत्र वदति न तु तत्र स ग्रन्थः स्वाभिमतः भट्टोजी दीक्षितस्य अभिमतः वर्तते यतः पूर्वमेव हरिग्रन्थः प्रदत्तः वर्तते भाष्यमपि तत्र प्रदत्तम् एतावता भट्टोजी दीक्षितः वस्तुतस्तु इत्यत्र निर्भरः नास्ति इति भैरव मिश्रेण सम्यक् प्रतिपादनं कृतम्। अग्रे इदानीं भवन्तः पश्यन्तु अयं विषयः आगतः
का विषय है यत्र गौण क्रिया निरूपिता शक्ति उक्ता अनुक्ता वा प्रधान क्रिया निरूपितापि तत्र कर्मत्व शक्ति वर्तते विरोधनी शक्ति अर्थात प्रधान क्रिया निरूपिता उक्ता अप्रधान क्रिया निरूपिता अनुक्ता अथवा प्रधान क्रिया निरूपिता अनुक्ता गौण क्रिया निरूपिता उक्ता त्रि गौण क्रिया निरूपिता उक्ता अनुक्ता वा तदवत प्रकाशते यथा प्रधानानुरोधी शक्ति भवति तदवत आत्मानं प्रकाशयति तत्र अप्रधान क्रिया निरूपिता शक्ति इति मूले प्रतिपादितम् किंतु कथम इदं ज्ञायते कुतः इदं आयाति इदानीं भाष्यं तत्र प्रमाणयति भाष्यं तथा वर्तते येन भाष्येण अस्माभिः ज्ञायते प्रधानानुरोधनी एव विभक्तिर्भवति अप्रधानानुरोधनी विभक्तिर्न भवति इत्यत्र भाष्यमेव प्रमाणम् अतएव स्वादुमीति सूत्रे भाष्ये तत्र ग्रंथं पश्चात् पठामः तत्रत्यः सर्वः विषयः पूर्वं मया उच्यते एकः प्रश्नः आगतः भाष्ये भाष्यकृता शंका कृता वर्तते कर्तरी कृत इति सामान्य सूत्रम् संपूर्णे कृत प्रत्यये कर्तरी कृत इत्यस्य अधिकारः वर्तते अर्थात् सामान्येन कृत संज्ञकाः सर्वेति प्रत्ययाः कर्तरी विहिताः सन्ति तत्र तत्र विशेष नियमेन कर्तरी कृत इत्यस्य बाधो जायते यथा तत्र हलस्य भावे बहूनि एवं भूतानि सूत्राणि सन्ति यैस्तावत् सूत्रैः कर्तरी कृत इत्यस्य बाधं कृत्वा तत्र तत्र अर्थ विशेषे प्रत्ययः जायन्ते एवं भवता सर्वं ज्ञायते अर्थात् कर्तरी कृत इति सामान्य सूत्रम् इदानीं प्रश्नः भवति अक्त्वा प्रत्ययः तुमुन प्रत्ययः डमुन प्रत्ययः इमे ये प्रत्ययः सन्ति ते प्रत्ययः कस्मिन् अर्थे भवन्ति यदि भवता यदि कश्चन अर्थ विशेषः नोच्यते तदा एतेषां सर्वेषां प्रत्ययानां सामान्य नियमेन कर्तर्येव विधानं स्यात् अतः भाष्यकृता वार्तिकृता एकं वचनं आरब्धं किमुक्तं यद्यपि तादृशं वचनं नास्ति किन्तु वचनस्य अर्थतः अनुवादं कृत्वा ग्रंथकारः इदानीं वक्ति यद्यपि तत्रत्यं भाष्यं अत्र टिप्पणी कृता सभापतिश्रमोपाध्यायेन तत्रत्यः ग्रंथः तत्रत्यं वचनं दत्तमासीत् दत्तं वर्तते किन्तु अनुवादं कृत्वा इदानीं प्रस्तौति हरिदीक्षितः तत्र किमुक्तं वार्तिकृता पश्यतु तत्र अस्ति तुमुन अक्त्वा डमुलादयः स्वान्वयिना समभिभ्यारितेन अनुप्रयुज्यमानेन समानाधिकरणे तदवाच्यकारके वक्तव्या तेन पक्त्वा ओदनो भुज्यते इत्यादौ ओदने द्वितीया न अन्यथा कृत्वात् अस्य कर्तरी आपत्तौ पचिक्रिया कर्मत्वस्य अनभिधानात् स्या स्यादेव इत्युक्त्वा न वक्तव्यम् एवमस्ति ओदनः पक्त्वा भुज्यते एवं शंका कृता पक्त्वा इत्यत्र त्वा प्रत्ययः पश्यतु यदि किमपि वचनं नास्ति तदा त्वा प्रत्ययः इदानीं कर्तरी भवति कर्तरी कृत इति नियमात् यदा त्वा प्रत्ययः कर्तरी तदा त्वा प्रत्ययेन कर्तृरूपः अर्थः उक्तः भवति कर्मकारकम् ओदनपदार्थः अनुक्तः अर्थात् कर्मत्वम् अनुक्तं भवति कर्मत्व शक्ति अनुक्ता अस्याम स्थितौ पचिक्रिया निरूपिताम अनुक्ताम
एवं च मुहु मुहु कस्यचित् दुर्वाणी आगच्छति। एवं च ओदनः पक्त्वा भुज्यते इत्यत्र पक्त्वा इत्यत्र त्वा प्रत्ययः यदि कर्तरि स्यात् तदा कर्तृरूपः अर्थः उक्तः। ओदनगतं कर्मत्वं पचिक्रियानिरूपितं अनुक्तं भवति तथा सति तत्र द्वितीया प्राप्नोति एषा शङ्का कृता वर्तते। तां शङ्काम् अपाकर्तुं तत्र वदति भाष्यकारः तर्हि एवं वचनं क्रियतां। किं वचनं पश्यतु, वचनमस्ति तत्र तुमुन अक्त्वाडमुलादयः, तुमुन अक्त्वाडमुलादयः स्वान्वयिना संविध्यारितेन अप अनुपरियुज्यमानेन समानाधिकरणे तदवाच्य कारके वक्तव्या। पश्यतु किं भवति, तुमुन अक्त्वाडमुलादयः स्वान्वयिना अनुपरियुज्यमानेन समानाधिकरणे तदवाच्य कारके वक्तव्या। अर्थात ओदनः पक्त्वा भुज्यते, पक्त्वा इत्यत्र त्वा प्रत्ययः कस्मिन् अर्थे भवति, तदा त्वा प्रत्ययस्य या प्रकृतिः पच धातुः तदर्थः पाकक्रिया, तदन्वयिनी भुजिक्रिया, तदवाचकः धातुः भुज धातुः, तस्मात् धातोः विहितः यः ते प्रत्ययः तत्समानाधिकरणे कारके तुमुनादयः वक्तव्या। अर्थात भुज्यते इत्यत्र ते प्रत्ययः यत् कारकं वक्ति, अर्थात तदवाच्यं यत् कारकं द्रव्यं तस्मिन्नेव कारके तुमुनादयः प्रत्ययः वक्तव्या। इदानीं किं भवति, कर्तरि कृत् इति नियमेन कर्तरि अर्थे त्वा प्रत्ययः प्राप्तः, किन्तु यदा इदं वचनम् आगतं तदा त्वा प्रत्ययस्य कारकम् वार्तिकृता दत्तं वर्तते। अतः यदि कर्तरि कृत् इति नियमः प्रवर्तते तदा किं भवति, अत्र अप्रधानक्रियानिरूपितां कर्मत्वशक्तिमादाय द्वितीयायाः शङ्का वर्तते। किन्तु यदा इदं वार्तिकवचनमागतं, किमागतम्, अक्त्वा तुमुन अक्त्वाडमुलादयः स्वान्वयिना संविध्यारितेन अनुप्रयुज्यमानेन समानाधिकरणे, समानाधिकरणे इत्यस्य तदवाच्य कारके वक्तव्या। तदा भुज्यते इत्यत्र ते प्रत्ययः यस्मिन् कारके तस्मिन्नेव कारके पक्त्वा इत्यत्र त्वा प्रत्ययः। यद्यपि पूर्वपक्ष वार्तिकमिदम् अत्र त्वा प्रत्ययः भवति अस्मिन् कल्पे, तत्र एवञ्च अत्र किं भवति, ओदनः पक्त्वा भुज्यते इत्यत्र वार्तिकसत्त्वे कदापि ओदन इत्यत्र द्वितीयाया प्राप्तिर्नास्ति। इदमेव भाति अत्र ओदन पक्त्वा भुज्यते इत्यत्र कदापि द्वितीया न भवति, प्रथमा एव भवति। अतः अस्य वार्तिकस्य यदा खण्डनं कृतं भगवता तस्मिन् पक्षेपि अत्र द्वितीया न भवेत् इति कल्पना कर्तव्या।
अग्रे भगवता किं कृतम् अब्बे कृताम भावे विधानम पश्यत अब्बे संज्ञा प्रयोजकाः ये खलु कृत प्रत्ययाः तेषां कृत प्रत्ययानां भावे विधानम अंगीकृत्य पूर्वोक्तम वार्तिक वचनम प्रत्याख्यातम त्रिपश्यतु पक्त्वा ओदना भुज्यते यदा वार्तिक वचनम तदा त्वा प्रत्ययः कर्मणि कर्म कारकम उभाभ्याम उक्तम एतावता द्वितीया न प्राप्नोति यदा अव्यकृतां भावे विधानम उच्यते तदा तु भुज्यते इति भुजि क्रिया निरूपिता कर्मत्व शक्ति उक्ता किंतु पक्त्वा इत्यत्र त्वा प्रत्ययः भावे पाक क्रिया निरूपिता कर्मत्व शक्ति अनुक्ता तदा तु द्वितीया प्राप्नोति फलैक्यं न भवति अतः फलैक्य संपादनाय यथा हरिणा प्रोक्तम तद अवश्यम अंगीकर्तव्यम् किमुक्तम हरिणा प्रधान क्रिया निरूपिता कर्मत्व शक्ति उक्ता अप्रधान क्रिया निरूपिता कर्मत्व शक्ति अनुक्ता अनुक्तापि कर्मत्व शक्ति उक्तवत् प्रकाशते एतावता प्रत्याख्यान पक्षेपि ओदना पक्त्वा भुज्यते इत्यत्र तत्र अप्रधान क्रियामादाय द्वितीया न भवति अपितु प्रधान क्रियामादाय प्रथमा एव जायते अस्तु अद्य नेट सम्यक् कार्यं न करोति बहुत्र बाधा भवति मध्ये मध्ये एतावत् पर्यन्तम् उक्त्वा पुनः एतद् भाष्यं श्वः वचमि अद्य एतावदेव अस्तु पुनरत्रैव वयं मिलामः अस्मिन्नेव आमुखपटले तत्र गतदिने अस्माभिः सर्वैः भागवत कथा श्रुता पुनः एवमेव अष्टम्यां प्रतिपदायां भागवत श्रवणं भवति अत्र महान् विषयः भाष्यमपि सर्वं वक्तव्यं भवति श्वः गुरुमः अस्तु माता जी आज नेट नहीं चल रहा है बीच बीच में हट जा रहा है हाँ लोग वो बंद नहीं होता है माता जी उसमें दिक्कत ये है एक बटन दबाने से बंद हो जाता है जितनी देर पार्ट करो उतनी देर उसको बंद कर दे जी जी माता जी बहुत ज्यादा बाधा दी थी बहुत अच्छा पार्ट चला था बहुत अच्छा पार्ट चला था बहुत बढ़िया पार्ट जी जी माता जी स्वास्थ्य आज तो बहुत लोग जुड़े हुए हैं 22 24 25 आज तो कुछ बढ़े हैं लोग मुकेश गुरु जी प्रणाम मुकेश बोलिए माता जी प्रणाम क्या समस्या तुम्हारी बोली हाँ बेटा खूब यश बढ़ाए भगवान बहुत यश बढ़े तुम्हारा जी जी माता जी बहुत यश बढ़े प्रणाम बढ़ ही रहा है हाँ कल्याण Thank you.